ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धश्च गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धश्च गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धश्च गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धश्च गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धश्च गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धश्च गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धश्च गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धश्च गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धश्च गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धश्च गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धश्च गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धश्च गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धश्च गुरुश्च
गुरुश्च शुक्राः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्राः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्राः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्राः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्राः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्राः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्राः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्राः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्राः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्राः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्राः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्राः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्राः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्
ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी
भानुः शशि भूमिसुतो बुधस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुधस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुधस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुधस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुधस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुधस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुधस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुधस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुधस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुधस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुधस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुधस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी
भानुः शशि भूमिसुतो बुधस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुधस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुधस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुधस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुधस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुधस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुधस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुधस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुधस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुधस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुधस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुधस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी
त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुधस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुधस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुधस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुधस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुधस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुधस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुधस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुधस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुधस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुधस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुधस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुधस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी
त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्रः शनि राहु केतवः
केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धश्च गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धश्च गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धश्च गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धश्च गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धश्च गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धश्च गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धश्च गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धश्च गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धश्च गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धश्च गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धश्च गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम् ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धश्च गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्
ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुः शशि भूमिसुतो बुद्धस्य गुरुश्च शुक्रः शनि राहु केतवः कुर्वन्तु सर्वे मम सुप्रभातम्।